नमो नीलग्रीवाय सहस्राभ्याय वेणुके अतो भगवो भवियन्धनुः कवतिनो विशल्यो मानवाङ्गुताणेषण्णशया जातेः त्रिवेणमस्ते बभूवते तनुः दयात्मान् परिते तन्वनो एतिरस्मान् विणुत अथो जैपुति समारे अस्मिन् निदेहितं शिवो नः सुमनामवनमस आयुधायानाथताय कृष्णवे उवाभ्यामुदते नमो माहुभ्यं भवरन्वणे मानो महन्तमुदमानो अर्वकं मानौक्षन्तमुदमानौक्षितं मानो मदीवितरं मोदमातरं मानः प्रिया मानस्तोके तनये मान आयुभिमानो गोकुमानो अश्वे मानो वीरारुद्रवामिनो बलीयः तदविवाहवामहे नमो हिरण्यवाहवे सेनाने दिशं जवदजे नमो नमो वृषेभ्यो हरिगेभ्यः पशूनां वदये नमो नमः शुकपिञ्जराय श्रीमदेवदेनां वदये नमो नमो हरिकेशायोपवीदिने पुष्टानां वदये नमो नमो भगुषाय व्याधिने नानां वदये नमो नमो भवसहिते जगतां वदये नमो नमो रुद्राय सदायिने क्षेत्राणां वदये नमो नमः सूताय हन्ते वणानां वदये नमो नमो रोहिताय सवदये वृषाणां वदये नमो नमो भुवन्तये वार्ययोगदीनां वदये नमो नमो मन्त्रिणे वाणिजायक्षाणां वदये नमो नमो दीर्घोघाय गन्धय देवतीनां वदये नमो नमः कृष्णाय जयाधावधे सुत्वानां वदये नमो सामानाय निर्यादिन आद्यादिनीनां वदये नमो नमो निगन्गिने कपुवाय शीलानां वदये नमो नमो निशेररे परिचराय रण्याणां वदये नमो नमो भञ्जते परिभञ्जते सायूनां वदये नमो नमो निगन्गिने पुष्कराणां वदये नमो नमः शिखाभ्यो शिखाभ्यो कृष्णां वदये नमो नमो सिमभ्यो नचञ्चलभ्यो लिङ्गानां वदये नमः नमः स्नेहिने गिरिधराय कलञ्चानां वदये नमो नमः हिकुमद्योदन्वाय वृषभो नमो नमः दन्वानेभ्यः प्रतिददाने वृषभो नमो नमः दशवासृष्टमो नमो नमो विसृतो विदिदशमो नमो नमः सभ्यो जागृशमो नमो नमः आसीने वशवो नमो नमः सिद्धो नमो नमः सभाभ्यः सभापतिवृषभो नमो नमो शेभ्यो स्वपतिवृषभो नमो नमो अभ्यादिनेभ्यो विविधन्दिवृषभो नमो नमः श्रीगुङ्गदीवृषभो नमो नमो गणेभ्यो गणपतिवृषभो नमो नमो गावेभ्यो गाधपतिवृषभो नमो नमो विषेभ्यो विषपतिवृषभो नमो नमो विरूपेभ्यो विषरूपे वृषभो नमो नमः सेनाभ्यः सेनानि वृषभो नमो नमो रथेभ्यो हरते वृषभो नमो नमः क्षत्रिभ्यः सङ्गृहीते वृषभो नमो नमो महद्भ्यो अर्वके वृषभो नमः नमः सख्यभ्यो रथकारे वृषभो नमो नमो कर्मारे वृषभो नमो नमो निकातेभ्यः पुञ्जिते वृषभो नमो नमः शृङ्गो मृगवृषभो नमो नमः कृभ्यः शवति वृषभो नमो भवाय च रुद्राय च नमः। शरभाय च पशुपतये च नमो नीलग्रीवाय च शितिगण्डाय च नमः कपटिने च वृतकेशाय च नमः सहस्राक्षाय च गतदन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीरुषमाय च कुमते च नमो रसाय च वामनाय च नमो बृहते च वर्गीयसे च नमो मृगाय च शिवे च नमो ध्याय च प्रथमाय च नमः शवे चाजिराय च नमः शीभ्याय च शीभ्याय च नमः पूर्व्याय च वसन्याय च नमो नादेयाय च वैश्यङ्गाय च नमः कोप्याय च वट्याय च नमो विघ्नाय च सभ्याय च नमो वेद्याय च विद्युत्याय च नमो वरजाय च वरजाय च नमो मात्याय च रेज्ञाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्कवे च परिपदये च नमो च भीमाय च नमो ग्रेवदाय च दूरेवाय च नमो अन्वे च अनीयसे च नमो वृषेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्याय च पार्याय च नमः तदरणाय चोदरणाय च नमस्तीर्थ्याय च कुर्याय च नमः अखिलाय च वेम्याय च नमः शिखर्याय च प्रवायाय च नमः किकुञ्चलाय च किरणाय च नमः प्रवर्तिने च पुलस्तेशाय च नमः कन्याय च प्रवर्त्याय च नमो हृद्याय च गोष्ठ्याय च नमः सन्ध्याय च गिरिजाय च नमो हृद्याय च गिरिजाय च नमः काट्याय च गवरेष्याय च नमः शुभ्याय च हरिभ्याय च नमः वागुभ्याय च रजस्याय च नमो लोक्याय च गुरुभ्याय च नमः ऊर्ध्याय च सूर्याय च नमः वर्णाय च वर्णशदाय च नमः उद्गृमाणाय च विणते च नमः आहिरते च प्रवितते च नमः गुरुभ्यो नमो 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 महागिरिकेभ्यो देवानागुरुदेभ्यो नमो विष्णुकेभ्यो नमो विष्णुकेभ्यो नमः निहतेभ्यः द्राते अन्नसुसरे दर्शनीलोहिता किञ्चनाममता इमा रुद्राय तपसे कपतिने गयद्वीराय प्रवरामहे मतीः यथा शमसतिमदे चतुष्पदे विश्वं पुषङ्ग्रामे अस्मिन्नरातुरम् जाते रुद्रशिवादनोः शिवा स्वाहा वेगजीवारुत वेगजी दया नो मृडजीवसे परिणो रुद्रसे त्रिवृणतु परिदेकस्य त्वरिरायो अवसिराम तव समेन श्लोकाय तनयाय मृडामेरुषमजिमदमजिवो सुमना भव परमे मृगायुधन्निदाय कृतिं वसान आचर विनाकां विप्रदागैः विगिरविलोहितनमसे सुभगवः यास्ते सहस्रकुम्भेतयोनिसन्निव पन्तः सहस्राणि सहस्रजो वावस्तवेतयः तासामीशानो भगवः पराचीनामुखाकृति असंज्ञाता सहस्राणि जेन्द्राणि भूम्यां देवागुं सहस्रयोजने वदन्वानि तन्मति अस्मिन् भाजने अन्तरिक्षे भवामति देवागुं सहस्रयोजने वदन्वानि तन्मति नीलग्रीवाः शितिगण्डामिव रुद्रावशिराः देवागुं सहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः शितिगण्डाः शर्वाद्याभ्यमाचराः देवागुं सहस्रयोजने वदन्वानि तन्मसि नीलग्रीवा विलोहितः देवागुं सहस्रयोजने वदनवाणि तन्मसि देवागुं सहस्रयोजने वदन्वानि तन्मसि भूतानामधिपतयो विशिखासा कपृथिनः देवागुं सहस्रयोजने वदन्वानि तन्मसि तीर्थानि प्रचरन्ति शिखाहसानि भङ्गिनः देवागुं सहस्रयोजने वदन्वानि तन्मसि एतेषु विविजन्ति पात्रेषु विवसो जनानां देवागुं सहस्रयोजने वदन्वानि तन्मसि एतावन्तश भूयातु दश दिशो रुद्रास्येकागुं सहस्रयोजने वदन्वानि तन्मसि नमो सुरुद्रेभ्यो ये दिवि एकामरकमिकवः तेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दशोदीची दशोद्वाः तेभ्यो नमोऽस्तु ते नो भन्तु ते नो मृडयन्तु ते यन्ति पवयचनो ते वेद। च नमः। नमो सुहृदेभ्यो ये अन्तरिक्षे ये वादैकवः तेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दशोदीचीर्दशोर्वाः तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते नमो सुहृदेभ्यो ये पृथिव्यां ये कामन्नविकवः तेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दशोदीचीर्दशोर्वाः तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते यन्तिनो यशनो द्वेषितमेकाञ्जं वेदमानिः। ॐ भगवते भवानी शङ्कराभ्यां नमः। महाभिषेकं समर्पयामि। शुद्धोदकम् ॐ त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवर्धनम् क्षीरमामृतात् गन्धोदस्नानीय। ॐ त्वं गन्धर्वाय स्वामिन्द्रस्वां बृहस्पतिः त्वामोकदे सोमो राया विद्वान् ॐ विदन्तनो गवदिनो विशल्यो वानवाङ्मुद अनेकन्नशयायिकवापुरुषनिकङ्गरी बृहस्पति प्रसूता सा नो मुञ्जन्तगुंहसः। नमः श्रुत्याय च मध्याय च नमः गात्याय च नीत्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्दाय च नमः परणाय च पर्णशदाय च नमः कुर्माणाय च विघ्नते च नमः गिरते च प्रविरते च नमः इकुकृत्योदनुकृशो नमो नमो महागीकेभ्यो देवानां नमो विजयेभ्यो नमो विग्रहवद्गेभ्यो नमः आगिरहतेभ्यः द्रावेन्दुपदे धरणीरलोहिता आसंप्रजानामेकां पशूनामाविर्मारो मोचनः किञ्चना मम इमं त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवसनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वसृष्टादतिष्ठदशङ्कुलं पुरुष एवेदगुं सर्वं यद्भूतं च वाक्यं उदामृतस्य शानो यदन्नेनाधिरोहति हेतावानस्य महिमातो यायाश पुरुषः पादोऽस विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्भवति पादो तेहा भवत्पुनः ततो विभङ्गग्रामसा शनानशनेरभिततो विराडजायत विराजो अधिपूरुकः स जातो अत्यरिकलवचात् भूमिमलो पुनः तस्मादया सर्वभूतः संवृतं मृगदा यं पशुस्तां चक्रे वायुर्यानारण्या ग्राम्यास्य सर्वभूतरितः सामान्यदिरे शन्धागुदिरे तस्मादयु तस्मादयाय तस्मादश्वायायन्दरेणीलो भयानदः गावो हरिः तस्मात् तस्मादायामयः तं यज्ञं हरिव्रजन् पुरुषं जातमग्रदा तेन देवा अययन्त सत्यारिकशये यत्पुरुषं व्यदधुः गणिता जगवयन्न मुखं किमस्यासीत् ब्राह्मणोऽस्य मुखमासीत् बाहुरायण्यः कृतः ऊरुतस्य यद्वैश्यः पद्मं शूद्रो अजायत चन्द्रवामनसो जातचक्षोः सूर्यो अजायत वायुश्च प्राणश्च मुखादभिरजायत। ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्वामिनः सर्वेतास्तेवाक्षोरुणस्ते रुद्राय पशुपतये कर्णाय अवलिता रौद्रा नभो रूपाः आर्यण्याः। देवीं परिवादमानाः सनो विश्वावयुनानि विद्वान् उमागुं परिपातु विश्वदा। ॐ भगवती भवानी शङ्कराभ्यां नमः। सुगन्धितैलं समर्पयामि। शुद्धोदकं समर्पयामि। ॐ शुद्धपादः सर्वशुद्धमानो मणिमानसवाशिना पशुपतये करणायम् अबलिप्तारौद्राणवरूपा पार्यन्याः। ॐ भगवती भवानी श्रीराभ्यां नमः। अङ्गप्रोक्षणं समर्पयामि। बोलिए शंकर भगवान की जय। साथ में भगवान शंकर जी की स्तुति करें, स्तुति सुने और साथ में भगवान शंकर जी के अंग सफाई कर रहे हैं, आरती कर रहे हैं। भगवान शंकर जी का ॐ दिव्यकुण्डलहारोज्ज्वल मस्तकोज्ज्वललोलितां गङ्गकुन्तलनेत्रमोज्ज्वल चन्द्रशीतलवासितां हस्तनिरमलदण्डत्रिशूल बालकोमलधासितां हे शिवापति पार्वतीपति पाहि मां भवसागर। हे शिवापति पार्वतीपति पाहि मां भवसागर। ब्रह्मरूपिणि रूपिणि विष्णुमोहिनि सर्वक्षेत्राणि शोभितां देहधारिणि विश्ववासिनि रूपकामिनि संस्थितां देवकामिनि नागपद्मिनि सर्वशिरोमणि सेवितां हे शिवापति पार्वतीपति पाहि मां भवसागर। हे शिवापति पार्वतीपति त्राहि मां भवसागर। मणिकर्पूररूपभास्कर पादनूपुरगर्जितं चन्द्रभास्कर कान्ति प्रभाकर कर्मकेशर सूचितां भूतखेचर सिंहशार्दूल वेदभूषण भूषितं हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। वह्निकर्पूररूप भास्कर पादिनूपुरमर्जितं चन्द्रभास्कर कान्ति प्रभाकर कर्मकेश्वर सूचितां भूतखेचर सिंहशार्दूल प्रेतभूषण भूषितां हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। पद्मलोचन नन्दिवाल शेषभूषण भूषितां भस्मलेपन चर्मधारण सृष्टिधारण प्रचर्चितां पञ्चयानन काममर्दन योग साधन साधिकां हे शिवापति पार्वतीपते त्राहि मां भवसागर। हे शिवापति पार्वतीपते त्राहि मां भवसागर। देवकिन्नर देवगोचर भूतराधर भूषितं आदिगोचर पार्वतीवर मंत्र साधन साधितं त्राहि मां शिव त्राहि मां शिव त्राहि मां हर वासितं शिवापति पार्वतीपति त्राहि मां भवसागरम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। बोलिए शंकर भगवान की जय। वस्त्रं समर्पयामि।